अथ द्विसप्तितमः सर्गः। तमुक्तवन्तं वैदेहं विश्वामित्रो महामुनिः उवाच वचनं वीरम् वसिष्ठ सहितो नृपम्। अचिन्त्यान्य प्रमेयानि कुलानि नरपुङ्गवा इक्ष्वा नैषां तुल्योऽस्ति कश्चन। सदृशो धर्मसम्बन्धः सदृशो रूपसम्पदा रामलक्ष्मणयोराजन् सीता चोर्मिलया सह। वक्तव्यं च नरश्रेष्ठ श्रूयतां वचनं मम भ्राताय वीयान् धर्मज्ञा एष राजा कुशध्वजः। अस्य धर्मात्मनो राजन् रूपेणाप्रतिमं भुवि सुताद्वयं नरश्रेष्ठ पत्न्यर्थं वरयामहे। भरतस्य कुमारस्य शत्रुघ्नस्य च धीमतः वरयामस्सुते राजन् तयोरर्थे महात्मनोः। पुत्रा दशरथस्येमे रूपयौवनशालिनः लोकपालोपमाः सर्वे देवतुल्यपराक्रमाः। उभयोरपि राजेन्द्र सम्बन्धेनानुबध्यताम् इक्ष्वाकोः कुलमव्यग्रम् भवतः पुण्यकर्मणः। विश्वामित्रवच श्रुत्वा वसिष्ठस्य मते तदा जनकः प्राञ्जलिर्वाक्यम् उवाच मुनिपुङ्गवौ। कुलं धन्यमिदं मन्ये येषां नो मुनिपुङ्गवौ सदृशं कुलसम्बन्धम् यदा ज्ञापयथ स्वयम्।
रुद्रं वः कुशध्वजसुते इमे पत्न्यौ भजेतां सहितौ शत्रुघ्न भरतावुभौ। एकाहना राजपुत्रीणां चतस्रूणां महामुने पाणीन् गृह्णन्तु चत्वारो राजपुत्रा महाबलाः। उत्तरे दिवसे ब्रह्मन् फल्गुनीभ्यां मनीषिणः वैवाहिकं प्रशसन्ति भगो यत्र प्रजापतिः। एवमुक्त्वा वचः सौम्यं प्रत्युत्थाय कृताञ्जलिः। उभौ मुनिवरौ राजा जनको वाक्यमब्रवीत्। परो धर्मः कृतो मह्यं शिष्योऽस्मि भवतो सदा इमान्यासन मुख्यानि आसातां मुनिपुङ्गवौ। यथा दशरथस्येयं तथा योध्यापुरी मम प्रभुत्वे नास्ति संदेहो यथार्हं कर्तुमर्हता। तथा ब्रुवति वै देहे जनके रघुनन्दनः राजा दशरथो हृष्टः प्रत्युवाच महीपतिम्। युवामसंख्येय गुणौ भ्रातरौ मिथिलेश्वरौ ऋषयो राजसंघाश्च भवद्भ्यामभिपूजिताः। स्वस्ति प्राप्नुहि भद्रं ते गमिष्यामि स्वमालयम् श्राद्धकर्माणि सर्वाणि विधास्यामीति चाब्रवीत्। तमापृष्ट्वा नरपतिं राजा दशरथस्तथा मुनीन्द्रौ तौ पुरस्कृत्या जगामाशु महायशाः। स गत्वा निलयं राजा श्राद्धं कृत्वा विधानतः
प्रभाते काल्यमुत्थाय चक्रे गोदानमुत्तमम् गवां शतसहस्राणि ब्राह्मणेभ्यो नराधिपः एकैकशो ददौ राजा पुत्रानुद्दिश्य धर्मतः सुवर्णशृङ्गाः सम्पन्नाः सवत्साः कांस्यदोहनाः गवां शतसहस्राणि चत्वारि पुरुषर्षभः वित्तमन्यच्च सुबहु द्विजेभ्यो रघुनन्दनः ददौ गोदानमुद्दिश्य पुत्राणां पुत्रवत्सलः ससुतैः कृतगोदानैः वृतस्तु नृपतिस्तदा लोकपालैरिवाभाति वृतः सौम्यः प्रजापतिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे द्विसप्ततितमः सर्गः।